दशकं 23 चित्रकेतूपाख्यानमु। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यथितसर्गविवृद्धिकामः आविर्बभूविद तदालसदष्टबाहुः तस्मै वरं दधिदतां च वधूमसिक्नीम्। तस्यात्मजास्त्वयुतमीस पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये स मुमोच शापं भक्तोत्तमस्त्व ऋषिरनुग्रहमेव मेने। षष्ट्या ततो दुहितृभिसृजतः कुलौघान् दौहित्रसूनुरधतस्य स विश्वरूपः त्वत्सोत्रवर्मितमजापयदिन्द्रमाजौ देवः त्वदीयमहिमा खलु सर्वजैत्रः। प्राक्सूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैर्मुह्यदवसस्तव माययासौ। तं नारदस्तु सममङ्गिरसादयाळुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चन विधौ नृपतिं न्ययुङ्क्त। स्तोत्रं च मन्त्रमपि नारदतोध लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वा व्यकुण्ठमथिरन्वभजद्भवन्तम्। तस्मै मृणालधवळेण सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतोऽनुतिभिः प्रसन्नो दत्त्वात्मतत्त्वमनुगृह्य तिरो ददाथ। त्वद्भक्तमौळिरधसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार। अत्यङ्गसङ्गविलयाय भवत्प्रणुन्नो नूनं सरौप्यगिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिसेपे। निःसम्भ्रमस्त्वयमयाचितशापमोक्षो वृत्तासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदं ते। त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालये स।